व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्ण अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य प्रथमाह्निकस्य व्याख्यानं चलति। अद्य अजाद्यतष्टा इति सूत्रस्य अथ च उगितश्च इति सूत्रस्य सति समये वनोरच इति सूत्रस्य च व्याख्यानं भवति। तत्रादौ अजाद्यतष्टाप् इति सूत्रे कीदृशः विचारः काशिकाग्रन्थे वर्तते तावत् काशिकादृशा वयं विचारयामः। अनन्तरं तत्र भाष्यदृष्ट्या विचारः भवति। अयादिभ्यः प्रातिपदिकेभ्यः अकारान्ताच्च प्रातिपदिकात् स्त्रियां टाप् प्रत्ययः भवति इति काशिकाग्रन्थे एतस्य सूत्रस्य अर्थः कथितः। अजादिभ्यः अर्थात् अजादिगण पठितानि यानि प्रातिपदिकानि तेभ्यः टाप् प्रत्ययः भवति। अथ च एवं किमपि प्रातिपदिकं यत् अकारान्तं वर्तते तस्मादपि टाप् भवति। कदा भवति? स्त्रियाम्। अत्र यद्यपि अत्र स्त्र्यर्थः तत्र वाचकत्वेन स्थितः द्योतत्वेन वा स्थितः इति विषये किमपि चिन्तनं काशिकाकारस्य नास्ति। किन्तु एतस्मिन् विषये अत्र सिद्धान्तकौमुदीकारः प्रतिपादयति यत् अत्र स्त्रीत्व अर्थः यः वर्तते सः अत्र द्योत्यत्वेन अभिलषितः वर्तते। अतएव अजादिनामकारान्तस्य वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इत्यर्थः अत्र कथितः वर्तते। अत्र टाप् इत्यत्र पकारः यः वर्तते सः स्वरसामान्यग्रहणार्थः। स्वरसामान्यग्रहणार्थः इत्युक्ते यतोहि यः पित् भवति अनुदात्तौ सुपितौ इति सूत्रेण अत्र अनुदात्तार्थं वर्तते इत्यर्थः इति वक्तुं शक्यते। तर्हि टकारः किमर्थः वर्तते इत्यपि अयं प्रश्नः भवितुमर्हति। तदा उच्यते टकारः सामान्यग्रहणविघातार्थः। सामान्यग्रहणविघातार्थः अर्थात् सामान्यग्रहणाय एव वर्तते। तत्र सामान्यग्रहणं न भवति विशेषस्य एवं ग्रहणं भवति ते सामान्यग्रहणविघातार्थः इति कथितं वर्तते। अत्र ये शब्दाः तत्र वर्तन्ते अजादिगणे पठिताः तेषु अत्र केचन शब्दाः दत्ताः भवन्ति। अजा एडका कोकिला चटका अश्व खट्वा एते शब्दाः अत्र अजादिगणे पठिताः वर्तन्ते। अतः एते समेऽपि शब्दाः सदैव तावत् तत्र स्त्रीलिङ्गाः एव भवन्ति तत्र टाप् भवति। अजा एडका कोकिला चटका अश्वा मूषिका बाला होडा पाका वत्सा मंदा विलाता पूर्वा पिहाणा अपरा पाहणा संभस्त्रा जिन क्षणपिंडेभ्यः फलात् सदकचकांत मांत शतैकेभ्यः पुष्पात् शूद्रा च महत्पूर्वा जातिः
कृञ्चा उष्णिहा देवविषा ज्येष्ठा कनिष्ठा मध्यमा एवं एते शब्दाः अजादिगणे पठिताः सन्ति। तत्र एतस्मिन् विषये यः गणपाठः स द्रष्टव्यः भवति। अत्र देवदत्त इति शब्द देवदत्ता इति यद् उदाहरणमत्र दत्तमस्ति तदुदाहरणमत्र अकारान्तस्य विषये वर्तते। अकारान्तस्य वाचो स्त्रीत्वं तत्र अकारान्तस्य उदाहरणं देवदत्ता। देवदत्तत्व संज्ञा विशिष्टा काचन स्त्री देवदत्ता इति कथ्यते। तत्र देवदत्त शब्दादपि टाप् प्रत्ययः। अत्र यथा अज शब्दः, एडक् शब्दः, कोकिल शब्दः, चटक् शब्दः, अश्व शब्दः, खट्व शब्दः देवदत्त एते ये शब्दाः सन्ति। यदा स्त्रीत्वम् एतेषां वाच्यं भवति तदा टाप् टाप् इत्यत्र टकारस्य इति संज्ञा चुटु इति सूत्रेण पकारस्य हलन्त्यम् इत्यनेन लोपे सति अत्र सवर्ण दीर्घा भवति। तेन अजा, एडका, कोकिला, चटका, अश्वा, देव, खट्वा, देवदत्ता इत्यादि प्रयोगाः भवन्ति। अत्र अजाद्यतष्टाप् इत्यत्र अतः इति तपर्करणं किमर्थं भवति इति प्रश्नः जायते। तत्र उच्यते तपर्करणं तत्कालार्थम्। तात्कालार्थम् इत्युक्ते अत्र अकारान्तः एव शब्दः गृहीतः भवति। यः अकारान्तः शब्दः नास्ति तस्य ग्रहणम् अत्र न भवति। तेन शुभं याः कीलालपाः ब्राह्मणी। अत्र शुभं याः कीलालपाः इत्यत्र शुभं याति इति शुभं या, कीलालं पिबति इति कीलालपा। कीलालं नाम जलम्, कीलालपा कीलालं पिबति इति कीलालपा। एते सर्वे तत्र स्त्रीलिंगाः अपि भवितुमर्हन्ति। शुभं याति काचन बाला तर्हि शुभं या सा भवति। कीलालं पिबति काचित् बाला कीलालपा भवति। तो कीलालपाः इत्येव स्यात्। तत्र क्युप्च इत्यत्र क्युप् प्रत्ययस्य कृते सति शुभं या कीलालपाः भवति। स्त्रीत्ववाच्ये स्त्रीत्वे द्वेतेऽपि यत्र, यतोहि अत्र शुभं या इति शब्दः, कीलालपा इति शब्दः ह्रस्व अकारान्तः नास्ति, अस्मात् हेतोः अत्र टाप् प्रत्ययः न भवति। एवं ब्राह्मणी इत्यत्र ब्राह्मणत्व जाति विशिष्टा स्त्री ब्राह्मणी। ब्राह्मणी इत्यत्र तु ङीप् भवति, अत्र टाप् न भवति। यतोहि अत्र ब्राह्मण ब्रह्मन् इति शब्दः वर्तते। ब्राह्मण इति शब्दः भवति। ब्राह्मण इति शब्दः तत्र ब्राह्मणत्व तत्र तु टापः प्राप्तिः भवति, किन्तु जातेरस्त्री विषयात् इत्यनेन तस्य बाधात् टापः अत्र ङीप् प्रत्ययस्ते ब्राह्मणी इति भवति। तेन ब्राह्मणी इति भवति। हल्याभ्य इति सुलोपः। अजादिग्रहणं तु क्वचित् जाति लक्षण ङीषि प्राप्ते, क्वचित् पुंयोग लक्षणे, क्वचित् पुष्पफलोत्तर पद लक्षणे, क्वचित् तु वयो लक्षणे ङीप्, क्वचित् टी लक्षणे टिल् लक्षणे हलन्तानां तु अप्राप्ते एव कस्मिंश्चित् आप विधीयते। अत्र अजादिग्रहणं किमर्थम्? तो अजादिग्रहणे विषये उच्यते क्वचित् जाति लक्षणे ङीषि प्राप्ते। यथा अत्र मूषिका, अश्वा, चटका, कोकिला, एडका एव रूपिणी अथ अजा इत्येव उच्यते। अजा इति अजत्व जाति विशिष्टा स्त्री। अत्र जातिरस्त्री विषयात् सूत्रेण अत्र प्राप्तिः आसीत्। एवं अत्र अजा, एडका, कोकिला, चटका इत्यत्र। एवं क्वचित् पुंयोग लक्षणे, यथा देवदत्तस्य स्त्री देवदत्ता इत्येव तत्र पुंयोग लक्षणे भवितुमर्हति। अथवा तत्र एवं तत्र तथा भूतः शब्दः भवितुमर्हति। यथा अत्र एवमेव तत्र गुण वयो लक्षण विषये तो वत्सा, मंदा, विलाता एव रूपेण बाला इत्यत्र। अत्रापि बाला इत्यत्र वत्सा इत्यत्र अत्र वै विषये अत्र प्राप्तः आसीत् प्रत्ययः, अन्यः प्रत्ययः। तर्हि एतान् सर्वान् तत्र अपवादत्वात् बाधार्थम् अत्र
वर्तते एवं टित् लक्षण टित् ढाणेंगे अत्र एवं भूतः शब्दः यः वर्तते यः टित् वर्तते तत्रापि वारणायि एवं हलन्तानां यथा अत्र उष्णीः शब्दः वर्तते देवविष् इति शब्दः वर्तते अत्र उष्णीः शब्दः हकारान्तः वर्तते न तु अकारान्तः तत्रापि टावार्थम् अत्र अजादि ग्रहणं कृतं वर्तते एवं शूद्रा च महत्पूर्वा जातिः इति तत्र पाठः वर्तते तत्र कः अर्थः शूद्रा च महत्पूर्वा जातिः इति वाक्यस्य शूद्रा च महत्पूर्वा जातिः इति गणसूत्रं वर्तते अत्र अजादिगणे एतत् सूत्रं पठितं वर्तते तस्य अयम् अर्थः शूद्रशब्दः शब्दशब्दात् टाप् टापम् उत्पादयति जातिश्चेत् भवति जातिश्चेत् वाच्य वर्तते तथा शूद्रत्व जाति विशिष्टा स्त्री शूद्रा तथापि अमहत्पूर्वा स्यात् तत्र महत् शब्दस्य पूर्व प्रयोगः न भवेत् इति कृत्वा अतएव शूद्रत्व जाति विशिष्टा स्त्री शूद्रा इति भवति पुंयोगे तो गीष एव भवति यथा शूद्रस्य भार्या शूद्री भवति पुंयोगादाख्यान्ति सूत्रेण अत्र गीष प्रत्ययः एव भवति महत्पूर्वस्य प्रतिषेधः महत्पूर्वस्य अत्र टाप् न भवति यथा महती चासौ शूद्रा इति महती चासौ शूद्रा इति महाशूद्री इति भवति महाशूद्र शब्दः अत्र आभीर जातिवाचकः वर्तते महाशूद्री शब्दः आभीर जातिवाचकः तत्र तदन्त विधिना टाप् प्राप्तः प्रतिषिध्यते अनेन कथं प्रतिषिध्यते ग्रहणवता प्रातिपदिकेन तदन्त विधिर्नास्ति इति तदन्त विधिः अत्र प्रतिषिद्धा भवति ग्रहणवता न प्रतिषिध्यते ग्रहणवता प्रातिपदिके तदन्त विधिर्न इति कथं तदन्त विधि तद यदात्र यतो यत्र तदन्त विधिना प्राप्तः प्रतिषिध्यते इति कथनमस्ति किन्तु ग्रहणवता प्रातिपदिके तदन्त विधिर्नास्ति इति यत् कथनं वर्तते तस्य निषेधात् तदन्त विधि कथं भवितुमर्हति इति प्रश्नः एतस्य विषये काशिकाकारः कथयति एतदेव ज्ञापकं भवति अस्मिन् प्रकरणे तदन्त विधिः एतदेव अत्र ज्ञापकं भवति एतस्मिन् प्रकरणे तदन्त विधिः भवति अन्यत्र न भवति तेन अतिधीवरी अतिपीवरी अतिभवति अतिमहति इत्यत्रापि तदन्त विधिर्जायते अस्मिन् प्रकरणे नाम अस्मिन् स्त्री प्रकरणे तदन्त विधिर्भवति अर्थात् स्त्री प्रकरणे तदन्त विधेर् निषेधः नास्ति अतएव अतिधीवरी इत्यस्यापि ग्रहणं भवति वनोरा च इति सूत्रेण अत्र जायते अतिपीवरी इत्यत्र अतिभवति इत्यत्र महति इत्यत्र एवं अजा एडका चटका अश्वा मूषिका इति इत्यत्र जातित्वादि ङीष् प्राप्तः आसीत् बाला होडा पाका वत्सा मंदा विलाता इत्यत्र वयोवाची वयोवाचित्वात् एतेषां तत्र ङीष् प्राप्तः पूर्वा पहाणा अपरा अपरा पहाणा अत्र एते टित्वा तत्र ङी प्राप्तः आसीत् अत्र पूर्वा पहाणा अपरा पहाणा अत्र णत्वं कथं तो अत्र उच्यते निपातनात् णत्वम् अत्र वर्तते एवं संवस्त्राजिन षण्पिण्डेभ्यः फलात् अर्थात् संपूर्वक यह फल शब्दः वस्त्र पूर्वक यह फल शब्दः अजिन पूर्वक फल शब्दः षण् पूर्वक फल शब्दः पिंड पूर्वक यह फल शब्दः तत्रापि टाप् भवति अनेन संवस्त्राजिन षण्पिण्डेभ्यः फलात् इति गणसूत्रेण तेन संफला वस्त्रफला अजिनफला षण्फला पिंडफला त्रिफला त्रिफला इत्यत्र द्विगुत्वात् अत्र कार्यं वर्तते त्रयाणां फलानां समाहारः अत्र द्विगुसमासः द्विगोष्ठ इति सूत्रेण अत्र ङी प्रत्ययः प्राप्तः आसीत् तत्प्रवाद्य अत्र त्रिफला इति टाप् भवति बहुव्रीह्यो त्रिफली संगति अत्र बहुव्रीहि सति इत्थं स्यात् सत्प्राक्काण्ड प्रान्त शतैकेभ्यः पुष्पात् सत्पूर्वकात् प्राक्पूर्वकात् काण्डपूर्वात् पूर्वकात् प्रान्तपूर्वकात् शतपूर्वकात् एकपूर्वकात् यः पुष्प शब्दः वर्तते तत्रापि टाप् भवति अनेन तत्र गणसूत्रेण तेन सत्पुष्पा प्राक्पुष्पा काण्डपुष्पा प्रान्तपुष्पा शतपुष्पा एकपुष्पा एक कर्ण इति ङीषः अपवादः पाककर्ण तत्र क्षम्यतां पाककर्ण इति ङीषः वादः एतस्य अत्र पाककर्ण इति सूत्रेण यद्यत्र अत्र
पाक पुष्पा इत्यत्र प्राप्तः भवति तस्य अत्र अपवादः भवति। शूद्रा च महत्पूर्वा जातिः एतस्य व्याख्यानं पूर्वं जातमेव। एवम् अत्र कृञ्चा उष्णिहा देविषा एते हलन्त शब्दः, कृञ्च शब्दः, उष्णिः शब्दः, देविष शब्दः। अत्र हलन्तत्वात् टापः प्राप्तिर्नास्ति, किन्तु अत्र अजादिगण पाठात् एतेभ्यः अपि टापि सति कुञ्चा उष्णिहा देविषा इति प्रयोगाः सिद्ध्यन्ति। ज्येष्ठा कनिष्ठा मध्यमा इति पुंयोगे ज्येष्ठस्य स्त्री ज्येष्ठा, कनिष्ठस्य स्त्री कनिष्ठा, मध्यमस्य स्त्री मध्यमा इति पुंयोगादाख्याम् इति सूत्रेण अत्र गीष प्राप्तः आसीत्। तं प्रवाद्य अनेन सूत्रेण अत्र टाप् भवति अजादित्वात्। एवं कोकिला शब्दः अपि जातिवाची वर्तते। मूलान्नयः इति अमूलः, जहाँ मूल शब्दात् यत्र नय समासः भवति तत्रापि स्त्रीत्व विषयं टाप् भवति मूलान्नयः इति गणसूत्रेण। एवं रूपेण सम्यक् व्याख्यानम् एतस्य सूत्रस्य काशिका ग्रन्थे वर्तते। अधुना वयं पश्यामः तावत् भाष्य ग्रन्थे कीदृशः विचारः भवति। भाष्ये तावत् अत्र एतत् गणसूत्रमेव वार्तिक रूपेण पठितमस्ति। शूद्रा च महत्पूर्वा, शूद्रा च महत्पूर्वा इति वक्तव्यं। शूद्रा अमहत्पूर्वा यत्र शूद्र शब्द यद्यपि शूद्रत्व जाति विशिष्टा स्त्री इति तत्र विग्रहे सति अत्र गीं सति शूद्री इति रूपं स्यात्, किन्तु अत्र शूद्रा च महत्पूर्वा अहत्पूर्वा यः शूद्र शब्दः तत्र तु टाप् भवति। यतोहि शूद्रा च महत्पूर्वा जातिः इति तत्र गणसूत्रं वर्तते एव, तस्य स्मरणं कारयति अयं वार्तिककारः शूद्रा च महत्पूर्वा इत्यनेन। अमहत्पूर्वा इति किमर्थं? महाशूद्री एवं रूपेण अत्र व्याख्यातम्। अत्र कैयटः सम्यक् शूद्रा च महत्पूर्वा जातिः इति इत्यस्य या शूद्रा च महत्पूर्वा इति वार्तिकस्य व्याख्यानं विदधाति। शूद्रा चेति जातिलक्षणः गीष अनेन टापा बाध्यते न तु पुंयोगलक्षणः। जातिलक्षणः गीष अत्र टापा तु बाध्यते, किन्तु पुंयोगलक्षणः गीष अत्र बाधितः न भवति। गौणमुख्योर्मुखे सम्प्रत्ययः इति न्यायात् मुख्यार्थवृत्तेर्हि शूद्र शब्दस्य ग्रहणात् तेन शूद्रस्य भार्या शूद्री इत्येव भवति, शूद्रा न भवति, किन्तु शूद्रत्व जाति विशिष्टा स्त्री शूद्रा भवति। एवं रूपेण अत्र कैयटः व्याख्याति। तस्यैव व्याख्यानस्य आश्रयणं काशिकाकारेणापि विहितं वर्तते। अत्र प्रश्नः भवति, यतो शूद्र शब्दः यादृशः तत्र वर्तते तथैव अत्र वर्तते, तर्हि शूद्रत्व जाति विशिष्टा स्त्री यथा शूद्रा भवति एवं शूद्रस्य स्त्री अपि शूद्रा, शूद्रस्य भार्या अपि शूद्रा भवेत्। कथं शूद्री इति? अर्थात् पुंयोगलक्षणस्य प्रत्ययस्य बाधकः कथं न भवति एतद् वार्तिकम् अथवा एतद् गणसूत्रम् इति विषये प्रश्नः जायते। तस्य उत्तरं ददाति कैयटः। गौणमुख्योः मुख्ये कार्यसम्प्रत्ययः। अत्र शूद्रत्व जाति विशिष्टा शूद्रा इत्यत्र मुख्यत्वेन शूद्र शब्दस्य ग्रहणं भवति। शूद्रस्य भार्या इत्युक्ते सा तत्र तत्सम्बन्धात् तत्र तस्य शूद्रत्वं वर्तते, न तु जन्मना तस्य शूद्रत्वम् अस्ति इति कृत्वा अत्र तस्य गौणत्वात् अत्र शूद्रा च महत्पूर्वा जाति इत्यस्य प्रवृत्तिः तत्र भवति। अतः अत्र गीप प्रत्ययः भवति, तेन शूद्रस्य भार्या शूद्री इत्येव जायते। अमहत्पूर्वा इत्यत्र महत् शब्दस्य अनुकरणात् लौकिकार्थाभिधायित्वाभावात् आत्वाभावः। अत्र अमहत्पूर्वा इति लिखितं वर्तते, अमहापूर्वा इति भवितव्यम्। अत्र अमहापूर्वा इति भवितव्यम्। अत्र एतद्विषये प्रश्नः। अमहत्पूर्वा इत्यत्र महशब्दस्य अनुकरण महशब्दः अत्र अनुकरण शब्दः वर्तते।
तो अनुकरणत्वात् अत्र लौकार्थी बाधायित्वं तत्र नास्ति, अतः अत्र आत्मं न भवति, अतः अमहत्पूर्वा इत्येव वर्तते। अमहत्पूर्वा इति किमर्थम् इति विषये महाशूद्री इत्युक्तं वर्तते। तत्रापि व्याख्याति न कैयटः अंतरंगत्वात् पूर्वं टापि कृते सुपि उत्पन्ने समासेन भाव्यम्, अर्थात अत्र शूद्र शब्द है, शूद्रत्व जाति विशिष्टि स्थिति शूद्रा एवं रूपेण भवति। अनन्तरं महती शूद्रा इति महाशूद्रा इति, ततश्च निर्वृत्तत्वात् टापः प्रतिषेधः अनर्थकः। तात्पर्यं किमस्ति, तत्र पूर्वं शूद्र शब्दः अन्तरंगात् पूर्वं टापि भवति, पुनः सुबुत्पत्तिर्जायते, अनन्तरं महती चासो शूद्रा इति विग्रहः भवति, तेन महाशूद्रा इत्येव स्यात्। कथम अत्र महाशूद्री इति विषये प्रश्नः जायते। अतः अत्र निर्वृत्तत्वात् टापः प्रतिषेधः अनर्थकः उच्यते। अत्र महाशूद्र शब्दः समुदायः एव, महाशूद्र शब्दः अत्र समुदायः एव आभिर्जातिवाचकः भवति। आभिरितु महाशूद्री इति कथितं वर्तते। तो महाशूद्र शब्दः एव आभिर्वाचकः वर्तते, तत्र आभिर्वाचकः एव महाशूद्र शब्दः। तत्र एवं नास्ति यत्र शूद्रा इति शब्दः वर्तते तत्र महती चासो शूद्रा इति महाशूद्री एव न भवति, भवति महाशूद्र शब्दः एव आभिर्वाचकः भवति। तर्हि महाशूद्रत्व जाति विशिष्टा स्त्री महाशूद्री इत्येव रूपेण एतस्य स्वरूपो निष्पद्यते। महाशूद्र शब्दः समुदायः एव आभिर्जातिवचनः, न तत्र अवयार्थः अस्ति यथा गौरखरः, यथा गौर एवं नास्ति, तत्र गौरखरः इति शब्दः यादृशः वर्तते तथैव अत्रापि बोध्यम्। एवं तत्र समुदाय व्युत्पादने अवयवार्थस्य स्त्रीत्वाभावात् तत् अविवक्षितैव अविवक्षितत्वैव समासः क्रियते। तत्र समुदाय व्युत्पादने अवयवार्थस्य स्त्रीत्वाभावात्, तत्र एवं भवति, समुदाय से यदा व्युत्पादनं क्रियते तदा अवयवार्थस्य स्त्रीत्वाभावात् तत्र स्त्रीत्वस्य अव्यक्षाम् आदायैव तत्र समासः पूर्वं भवति। महान् चासो शूद्र इति महाशूद्रः, महाशूद्रस्य महाशूद्रत्व जाति विशिष्टा स्त्री महाशूद्री एव रूपेण भवति। ततश्टापि प्रतिषिद्धे जाति लक्षणः ङीष एव भवति। एवं अत्र विचारः कैयटेन विहितः। अग्रे तावत् विचारः भवति यत जातिरिति वक्तव्यम्, या हि महती शूद्रा सा महाशूद्रा भवति। अर्थात् यत्र जाति विषये तत्र जातिरिति वक्तव्यम्। महाशूद्र शब्द समुदायः यदा जातिवाची तदा टापः प्रतिषेधः। यदा तु महत्व विशिष्टा शूद्रा प्रतिपादयिषेता तदा महाशूद्रा इत्येव भवति। तात्पर्यं किमस्ति, यदा महाशूद्रा आभिर्वाचकः तदा स्त्रीत्व विवक्षायां यदा टाप् क्रियते यदा तदा तु तत्र ङीपिषति महाशूद्री इति जायते। किन्तु यत्र जाति विवक्षिता भवति, शूद्रत्व जाति विशिष्टा इति शूद्रा महती चासो शूद्रा इति विषये तु टाप एव भवति, महती महाशूद्रा एव तत् कार्यं भवति, न तु तत्र महाशूद्री भवति इति कथनस्य आशयः। अतएव कैयटः एतस्य प्रतिपादनं विहाति। महाशूद्र शब्द समुदाय यदा जाति वजी तथा टापः प्रतिषेधः, यदा तु महत्व विशिष्टा शूद्रा प्रतिपादयिषिता भवति तदा तु महाशूद्रा इत्येव प्रयोगः जायते। असति तु जाति ग्रहणे अमहत्पूर्वेति प्रतिषेध सामर्थ्यात् अंतरंगोऽपि टाप बाध्येत, ततश्च अत्रापि ङीष् प्रसज्यते। असति तु जाति ग्रहण, यदा जाति ग्रहण न क्रियते तदा अमहत्पूर्वा इति प्रतिषेध सामर्थ्यात् अंतरंगः यद्यपि टाप वर्तते तथापि बाध्येत, ततश्च अत्र ङीष् प्रसज्यते, ङीष् प्रसज्यते इति एव विरूपेण तस्य व्याख्यानं जातम्। अत्र किञ्चित् अतिरिक्त चिन्तनं वर्तते नागेशु भट्टस्य, किञ्च तत् विचारयामः वयम्।
नागेशः कथयति अत्र असति तु जाति ग्रहणे अमत्पूर्वेति प्रतिषेध सामर्थ्यात् अन्तरोगटात् बाध्येत इति प्रतीकमादाय अत्र नागेशः वदति एतत् सर्वं चिन्त्यम् अर्थात् यत् पैय्यट् कथनं वर्तते तद् विचारणीयमस्ति। कीदृशं विचारणीयमस्ति अत्र उच्यते आभीरजातिवाचि महाशूद्रशब्दे प्रतिषेधावकाशात्। आभीरजातिवाचि यत् महाशूद्र शब्दः वर्तते तत्र अमहत्पूर्वा इत्यस्य प्रतिषेधस्य अवकाशः वर्तते। न च अनर्थकः तत्र शूद्रा शब्दः इति तदन्ते प्राप्त्यभावात् अनर्थकः प्रतिषेधः। तत्र प्रश्नः भवति न च अनर्थकः तत्र शूद्रा शब्दः अर्थात् तत्र महाशूद्र शब्दे अत्र शूद्र शब्दः अनर्थकः यतोहि समुदायः अर्थवान् भवति समुदायस्य एकदेशः अनर्थकः भवति। तत्र अनर्थकः शूद्र शब्दः तदन्ते प्राप्त्यभावात् तदन्ते अर्थात् महाशूद्र शब्दे प्राप्त्यभावात् तत्र टापः प्राप्त्यभावात् तस्य प्रतिषेधः अनर्थकः। महाशूद्रावयव शूद्र शब्दस्य अनर्थके तदन्तात् टापः प्राप्तिरेव न इति निषेध वैयर्थ्यानुद्धारात् जातिरित्य सुतरां वैयर्थ्यानुद्धाराच्च। अर्थात् शूद्रावयव यः शूद्र शब्दः तस्य यदा अनर्थकः स भवति तदन्तात् टापः प्राप्तिरेव नास्ति यतोहि सार्थकात् शब्दात् प्राप्तिर्भवति। अतः निषेधस्य किमपि औचित्यं न आयाति निषेध वैयर्थ्यानुद्धारात्। जातिः यदा उच्यते जातिः इत्यत्र सुतरां वैयर्थानुद्धाराच्च जातिः यदा उच्यते तर्हि तत्र तु प्राप्तिर्भवितुमर्हति। एतद् विषये तत्र उच्यते वस्तुतो या हि महती शूद्रा तद्विवक्षयां जातिमात्र विवक्षया कुक्कुटाण्डादौ इव शूद्रा शब्देन समासे ततः स्त्रीत्व विवक्षयां निषेधे असति जाति लक्षणः गीष मा भूत इत्येतदर्थम्। तत्र महत्पूर्वा इति शब्दः तत्र वर्तते। महाशूद्र शब्दे शूद्रश्च अर्थवान् इति भाष्यास्य अर्थात् महाशूद्र शब्दे शूद्र शब्दोपि अर्थवान् वर्तते इति भाष्यमादाय एतत् वर्तते। अतः एतत् कथनं चिन्त्यं वर्तते यत् असत् इति जाति ग्रहणे अमहत्पूर्व प्रतिषेध सामर्थ्यान्तरोगोऽपि टाप् बाध्येत एतत् कथनम् उचितं नास्ति इत्यनेन एतस्य अपरं समाधानं नागेशभट्टेन अत्र विहितमस्ति। अग्रे तावत् शूद्र शब्दः अजादिषु पठ्यते। शूद्र शब्दः अर्थात् शूद्रा च महत्पूर्वा जातिः इति यद्वार्तिकं वर्तते तस्य ग्रहणम् आवश्यकं न वा इति विषये चिन्तनमस्ति। तत्र उच्यते शूद्र शब्दः अजादिषु पठ्यते। तत्र कः प्रसंगः यन्महत्पूर्वात् स्यात्। तत्र यतोहि शूद्र शब्दः तत्र अजादिगणे पठितः वर्तते। तत्र एवं भूतः प्रसंगः यद् महत्पूर्वात् स्यात् अमहत्पूर्वात् स्यात् वा नैव प्राप्नोति नार्थ प्रतिषेधः ततः प्राप्तिरेव न स्यात् यतोहि ग्रहणवता प्राप्तिर्गरे तदन्त विधिर्नास्ति इति रीत्या अत्र अजादिगणे येषां पाठः तानि सर्वाणि प्रातिपदिकानि ग्रहणवन्ति सन्ति। अतः तत्र तदन्त विधि स्यादेव नहीं। यदा न स्यात् तर्हि महाशूद्र शब्दात् टापः प्राप्तिरेव नास्ति तर्हि किमर्थं निषेधः इति प्रश्नः। नैव प्राप्नोति नार्थः प्रतिषेधेन तदन्त विधिना प्राप्नोति ग्रहणवता प्राप्तेन तदन्त विधि प्रतिषिध्यते इति कैयट् तत्र भाष्यकारः समाहितवान्। एतस्मिन् विषये भाष्यकारः एव स्वयमेव तत्र वदति एवं तर्हि ज्ञाप्यते आचार्यः भवति इह तदन्त विधि इति। अत्र ज्ञाप्यते अनेन वार्तिकेन इति ज्ञाप्यते
यत ग्रहणवता प्रातिपदिकेन तदन्ते विधिर्नास्ति इति इयं परिभाषा तावत् एतस्मिन् विषये न प्रवर्तते। प्रश्नः भवति ग्रहणवता प्रातिपदिक तदन्ते विधिर्नास्ति इति इयं परिभाषा स्त्री प्रत्यय विषये न प्रवर्तते, तत्र प्रमाणं किमस्ति, प्रयोजनं च किं वर्तते? तत्र प्रयोजन विषये वदति किमेतस्य ज्ञापने प्रयोजनम् उच्यते यथा भवति इत्यतः उगितस्य सूत्रेण किं भवति, अति भवति इत्यत्रापि भवति। एवं महत् शब्दात् उगितस्य किञ्चित् महति इति भवति, एवं अति महति इत्यत्रापि भवति। तो अत्र तदन्ते विधि सिद्धा भवति। जाति रीति च वक्ष्यामि, तत्र जाति इत्युच्यते। एतच् ज्ञाप्यते पंचाजी दशाजी अत्रापि प्राप्नोति। यदा जातेः ग्रहणं क्रियते तर्हि अत्रापि प्राप्तिः स्यात्। अत्र एतस्मिन् विषये कैयटस्यापि किञ्चित् कथनं वर्तते, तद्विषये वयं पश्यामः। अति भवति इति प्रतीकमादाय भवन्तम् अतिक्रान्ता महान्तम् अतिक्रान्ता एवं रूपेण अत्र कुगति प्रादेः इत्यनेन यः अत्र समासः भवति। उगितस्य इत्यनेन उगितन्तात् अपि ङीप्स् भवति। गौरादिषु बृहत् शब्दस्य महत् शब्दस्य अत्र पाठः न करणीयः। तथा च शतुरनुमः नद्यजादि इत्यत्रापि नद्यजाद्युदात् तत्ते बृहन्महतोः उपसंख्यानम् इत्युक्तं वर्तते। अन्यथा ङीषः एव उदात्तत्वेन सिद्धत्वात् किं ङीपः उदात्त विधानेन इति अत्र विचारः भवति। विभक्ति उदात्तार्थं तद्वचनम् इति चेत् यदा इत्थमुच्यते किं गौरादिषु पाठेन प्रयोजनम् इति प्रश्नः भवति, तदा उच्यते अनुपसर्जनाधिकारात् चाति महति इत्यत्र गौरादित्वात् अत्र ङीष भावात् उगिल्लक्षणः ङीप् अत्र कर्तव्यः। तस्य च उदात्तत्वम् उपसंख्यानेन कर्तव्यम् एवं रूपेण व्याख्यातवान् कैयटः। जातिरिति वक्ष्यामि इति विषये उच्यते। अन्यथा अमहत् पूर्वा इति असति प्रतिषेधे महाशूद्री महाशूद्रा शब्दयोः विषय विभागेन कथं साधुत्वं प्रतीयेत इति रीत्या अत्र जातिः इति वक्ष्यामि इति कथनस्य आशयः इत्यपि आशयं प्रकटितवान् तत्र कैयटः। अग्रे यावत् तावत् भाष्यकारः कथयति यदि एतच् ज्ञाप्यते अर्थात् इत्थं ज्ञाप्यं भवति पंचाजी दशाजी अत्रापि प्राप्नोति। अत्रापि अज शब्दः वर्तते। अजान्तत्वात् पंचाजी इत्यत्र दशाजी इत्यत्रापि अत्र टाप् स्यात् उच्यते नैष दोषः। अजादिभिः अत्र स्त्रियं विशेषयिष्यामः। अजादिभिः अत्र स्त्रियं विशेष्यामः। अजादीनां यद् वाचे स्त्रीत्वम् अतएव उक्तं वर्तते। अजादीनां यद् वाचे स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इति कथनस्य आशयः वर्तते। तो तेन अजादि प्रातिपदिकाभिधेय समवेतं स्त्रीत्वत्वं गृह्यते। पंचाजी इत्यत्र समासा विधेय समाहारगतं स्त्रीत्वं न तु अजादि शब्दगतं स्त्रीत्वम्, अतः टापः प्रसंगः नास्ति इति ज्ञातव्यं वर्तते। यद्यपि प्रत्यासत्यात्र स्त्रीत्व विशेषण उपक्षीणीयमानानामपि अजादीनावेव प्रकृतित्वं विज्ञायते सामर्थ्याद्वा। एवं तु सति अमहत् पूर्व इति प्रतिषेधः न वक्तव्यः इति तत्र कैयटः समादधाति। न हि महाशूद्री इत्यत्र शूद्राधिकृतं स्त्रीत्वम् इति टापः प्रसंगाभावः एवं रूपेण अत्र एतस्य विषये प्रतिपादनं जातम्। अग्रे तावत् सूत्रं भवति उगितश्च इति सूत्रं वर्तते। उगितश्च इति सूत्रविषये तत्र तावत् पूर्वं काशिकाकारः किं वदति वयं पश्यामः। काशिकाकारः कथयति उगितश्च इति सूत्रविषये उग इत यत्र संभवति यथा कथंचित् तत् उगित शब्दस्वरूपम्। अर्थात् उक इति। उक इत्युक्ते तत्र यत्र उकारस्य ऋकारस्य लृकारस्य इति संज्ञा वर्तते। तो
उग इत यत्र, अर्थात उकार ऋकार ऋकारः यत्र इत संज्ञकः वर्तते तत्संभवति यथा कथंचित तत् उगित शब्द स्वरूपं भवति। तो उगिदन्तात् शब्दात् स्त्रियां वर्तमानात् स्त्री द्योतकात् स्त्रियां वर्तमानात् तत्र ङीप् प्रत्ययः भवति यथा अत्र भू धातुः तस्मात् शत्रि प्रत्ययः। शत्रि प्रत्यय कृते शति शकारस्य ऋकारस्य संज्ञायां जासायां तस्लोपे श्लोपे कृते सति भू अत इत्यवस्थायाम् अत्र शप् प्रत्ययः तस्यापि अनुबन्धलोपः सार्वधातुक संज्ञा गुण अवादेशे कृते सति भाव अत इत्यवस्थायां तुगुणे पर रूपे सति भवति इति जायते। भवति इत्यत्र ऋकारः इत संज्ञकः शत्रि इत्यत्र समाद्येतोः भवति इति उगित भवति। अतः स्त्रीत्व विवक्षायां भवत शब्दात् उगितस्य सूत्रेण ङीपि सति भवति इति रूपं सिद्ध्यति। एवं अति भवति इति पचन्ति इति यजन्ति इति एव रूपेण अत्र सिद्ध्यन्ति। शप् शन और नित्यम इत्यनेन अत्र पचन्ति इत्यत्र यजन्ति इत्यत्र नुम जायते। भवति इत्यत्र अति भवति इत्यत्र तु न भवति। अत्र एवं रूपेण अत्र विचारः वर्तते। धातु उगितः प्रतिषेधः न एवं क्षम्यतां भवति अति भवति इत्यत्र डवतु प्रत्ययः वर्तते। भाति इति भवान् भाति या सा भवति डवतु प्रत्ययान्तः भा धातुः अत्र डवतु प्रत्यये कृते सति अत्र भवत शब्दः वर्तते। अतएव अत्र नुम् नास्ति। यदा भूधातोः अत्र क्रियते तदा तु नुम् भवितुम् अर्हति शप्सेनो नित्यमिति। पचन इत्यत्र तु भवति पचन्ति यजन्ति। धातुः उगितः प्रतिषेधो वक्तव्यः। यदा धातुः उगित भवति तस्मात् शब्दात् तत्र तु न भवति। यथा उखाश्रत उखाश्रत इत्यत्र पर्णध्वत इत्यत्र अत्र किमस्ति अत्र उखाश्रत इत्यत्र यदि अत्र उखपूर्वक स्रंस धातुः पर्णपूर्वक ध्वंस धातुः वर्तते तदा अत्र उखाश्रत पर्णध्वत किप्च इत्यनेन अत्र उखाश्रत उखा स्रंस्यते पर्णानि ध्वंस्यन्ते इति विग्रहे अत्र भवति एव रूपेण। तो अत्र किमस्ति स्रंसु ध्वंसु इति धातुः। अत्र धातुः उगित वर्तते। स्रंसु इत्यत्र उकारः उदित वर्तते। ध्वंसु इत्यत्र अत्र भवति। अतः अत्र अनयोः उगितत्वात् इत्यपि धातुः अत्र उगित वर्तते किप् प्रत्ययस्तथा नास्ति। अतः यद् अत्र प्राप्तः भवति तस्य प्रतिषेधः अर्थात् अत्र उगितस्य सूत्रेण ङीप् प्रत्ययः न जायते। अंचतेश्चोपक संख्यानं किन्तु अंचु धातु यद्यपि उगित वर्तते यद्यपि तत्र धातोरुगितः प्रतिषेधो वक्तेन तस्य प्रतिषेधः भवति किन्तु अंचतेश्चोपसंख्यानम् अत्र अंच धातुः ग्रहणं भवितुम् अर्हति। फलतः अत्र प्राची प्रतीचि उदीचि इत्यत्र ङीप् प्रत्ययः अनेन जायते। एवं रूपेण एतस्य विचारः सञ्जातः। अधुना विचार्यते भाष्ये कीदृशः विचारः समागतः। अतः अत्र भाष्य दृष्ट्या विचारः भवति। अत्र भाष्ये उगितस्य सूत्रे उच्यते कथमिदं विज्ञायते उगितः प्रातिपदिकात् इति। आहोस्वित उगिदन्तात् प्रातिपदिकात् इति। अत्र उगितस्य इत्यत्र उगितः इत्यत्र कः अर्थः। तो हि प्रातिपदिकात् इत्यस्य तु अधिकारः वर्तते। उगितः प्रातिपदिकात् ङीप् भवति इति तस्य अन्वयः जायते किन्तु अर्थः कः स्यात्। उगितः प्रातिपदिकात् यथोक्तमेव उगितः प्रातिपदिकात् ङीप् प्रत्ययः भवति इति कथनीयं वा अथवा अत्र तदन्त विधिः स्यात्। तेन उगिदन्तात् प्रातिपदिकात् ङीप् भवति किं करणीयम् अत्र प्रश्नः जायते।
तस्मिन् विषये भाष्यकारः पृच्छति भवतु नाम उगिताः प्रातिपदिकादिति भवतु उगिदन्तात् प्रातिपदिकाद् इति वा भवतु अनेन किम् आयाति अनयोः कतौ पक्षः भवेत् तर्हि प्रथम पक्षे कः दोषः के च गुणाः द्वितीय पक्षे कः दोषः के च गुणाः इति विषये किञ्चातः इत्यनेन पृष्टः भवति तद्विषये भाष्यकारः यदि विज्ञायते उगितः प्रातिपदिकादिति सिद्धं भवति भवति महति इति अत्र यदा अत्र उगिदात् प्रातिपदिकादिति कहते तथा किं भवति यह प्रातिपदिक उगित भवति यथा भू भा धातोः डवतु प्रत्यय कृते सति अत्र भवति इति शब्दः भवति एवं महत् शब्दात् अत्र शत्र प्रत्यय महति इति रूपं भवति अत्र भवति महति इति उगितः प्रातिपदिक वर्तते फलतः अत्र तु भवितुम् अर्हति भवति इत्यर्थः किन्तु अति भवति अति महति इत्यस्य अनयोः सिद्धिर्न जायते यदा उच्यते तदन्त विधिना भविष्यति तन्तद्विधि स्यात् तेन उगिदन्तात् प्रातिपदिकात् स्त्रियां वर्तमानात् अत्र ङी भवति इत्यर्थः स्यात् तदा उच्यते तदन्त विधि तु न भवितुम् अर्हति कथं ग्रहणवता प्रातिपदिकेन तदन्त विधिर्नास्ति एवं रूपेण अत्र तदन्त विधिर्न भविष्यति इत्यनेन निषेधात् उच्यते अथ विज्ञायते उगिदन्तात् प्रातिपदिकात् भवतु नाम यदा अयं दोषः वर्तते अति भवति अति महति इत्यत्र न भवितुम् अर्हति उगिदात् प्रातिपदिकात् स्वीकारे तर्हि उगिदन्तात् प्रातिपदिकात् स्वीक्रियते तर्हि अति भवति अति महति इत्यनयोः सिद्धिः स्यात् किन्तु भवति महति इति न सिद्ध्येत् तदा उच्यते अत्र तु कश्चन दोषः यतो हि अत्र भवति महति अपि व्यविदेशद् भावेन तत्र उगिदन्तत्वं तत्र आगच्छेत् तर्हि भवति इत्यत्रापि ङीः स्यात् महति इत्यत्रापि ङीः स्यात् कः दोषः तदा उच्यते पक्षद्वये अपि कश्चन दोषः उभयथा च निर्गोमति निर्यवमति इत्यन सिद्ध्यति यतो हि निर्गोमत शब्दः निर्यवमत शब्दः न तु उगिद वर्तते न तु उगिदन्त वर्तते तर्हि अत्र कथं स्यात् किं कारणं प्रत्ययग्रहणीयवस्था सविहितस्तदादेः तदन्तस्य ग्रहणम् कारणं वर्तते प्रत्ययग्रहणे यदा उगित प्रत्ययः क्रियते तो प्रत्ययग्रहणे तस्य ग्रहणं भवति तदन्त तदादेव ग्रहणं भवति तस्मिन् गृहे तदन्तस्यापि पुनः तदादेरपि ग्रहणं भवति अत्र तदादित्वेन निर्गोमत इति शब्दः निर्यौमत इति शब्दः उगिदत्वेन गृहीतः न स्यात् अतः अत्र ङी प्रत्ययः कथं सिद्धेत् इति प्रश्नः निर्गोमति निर्यवति न सिद्ध्यति प्रत्ययग्रहणे यस्मात् सविहितः तदादिर्ग्रहणं तदादित्वे निरि इति अधिकं वर्तते अतः ग्रहणं न भवितुम् अर्हति निर्गोमति इति प्रतीकमादाय कैयटः कथयति आद्ये पक्षे गोमति इत्यत्रापि न सिद्ध्यति उगित्वं मतुपः गोमान् इत्यादौ नुमर्थं स्यात् द्वितीये गोमति इति न सिद्ध्यति मतुपः उगित्वात् तदन्तत्वाच्च गोमत शब्दस्य अत्र तदन्तत्वं वर्तते केवलं गोमतः निष्क्रान्ता इति समासे तु कृते निरादेः समुदायात् मतुपः विधानाभावात् ङीप् न स्यात् तात्पर्यं किं गोमत शब्दः उगित नास्ति उगिदन्तं वर्तते यदा तत्र उगितात् प्रातिपदिकात् ङीप् इति अर्थः क्रियते तर्हि गोमत शब्दात् न भवति गोमत शब्दः उदित नास्ति तत्र उगिदन्तं वर्तते उगित नास्ति यदा अत्र उगिदन्तात् प्रातिपदिकात् इति उच्यते तर्हि गोमतः निष्क्रान्तः इस समासे कृते निरादेः समुदायस्य मतुवः विधानं न भवति अपितु गोमत तत्र गो शब्दातेव मतुवः विधानं निर्गोमत शब्दात् मतुवः विधानं नास्ति अतः अत्र निर्गोमति शब्दस्य उगिदन्तत्वाभावात् अत्र ङी प्रत्ययः न स्यात् इति कथनस्य आशयः तदा भाष्यकारः कथयति उभयत्र दोषः तर्हि समाधानं किं स्यात् भाष्यकारः तत्र
प्रश्न कर्तरि एव भारं ददाति यथेच्छस्तथास्तु। भवान् किं वाञ्छति? भवान् वाञ्छति उगिदन्तात् प्रातिपदिकात् ङीप् भवेत् तर्हि सः एव अर्थः भवेत् नाम। भवान् वाञ्छति यत् उगितः प्रातिपदिकात् ङीप् प्रत्ययः तर्हि सः एव अर्थः अस्तु। तदा तत्र प्रथमः अर्थः एव स्वीक्रियेत तर्हि कः दोषः? अस्तु तावत् उगितः प्रातिपदिकात् इत्येव अर्थः स्वीक्रियते। तर्हि यद् उच्यते अति भवति अति महति इत्यनयोः सिद्धि कथं स्यात्? तदा उच्यते तदन्त विधिना भविष्यति। तदा उच्यते भवान् कथयति तदन्त विधिना भविष्यति, तदन्त विधि तदन्त विधेस्तु निषेधः भवति ग्रहणवता तदन्त विधि नास्ति इति तत्र परिभाषया। तदा उच्यते नैतत् प्रातिपदिक ग्रहणम्, अत्र प्रातिपदिक ग्रहणं नास्ति, अर्थात् केवलं प्रातिपदिकस्य ग्रहणं न वर्तते। तर्हि प्रातिपदिका प्रातिपदिकयोः एतत् ग्रहणम्, अत्र प्रातिपदिकस्यापि ग्रहणं भवति अप्रातिपदिकस्यापि ग्रहणं। प्रातिपदिका प्रातिपदिकयोः एतत् ग्रहणं वर्तते। तदा उच्यते भवतु नाम तर्हि ग्रहणवता प्रातिपदिक निषेधस्य भावात् अति भवति इत्यस्यापि सिद्धिः स्यात्, अति वहति इत्यस्यापि सिद्धिः स्यात्, अर्थात् भूतानां प्रयोगाणां सिद्धिः स्यात्। तर्हि अत्र न कश्चन दोषः। उगितः प्रातिपदिकात् स्त्रियां वर्तमानात् ङीप् भवति इत्येव अर्थः स्वीक्रियेत। अथवा पुनरस्तु उगिन्तात् प्रातिपदिकात् तर्हि भवति महति इत्यस्य सिद्धिः कथं स्यात्? पूर्वमेव समाधानम् अत्र अपि कथयति व्यविदेशोद्भावेन भविष्यति। ननु चोक्तं व्यविदेशोद्भावः प्रातिपदिकेन, अप्रातिपदिकेन व्यविदेशोद्भावः तत्र प्रातिपदिकं वर्तते। तदा उच्यते नैतत् प्रातिपदिक ग्रहणं प्रातिपदिका प्रातिपदिकयोः प्रातिपदिका प्रातिपदिकयोरेतत् ग्रहणं। तात्पर्यं किम् आयतमनेन? अनेन तात्पर्यं भवति यत् केवलं प्रातिपदिकस्य यत्र ग्रहणं तत्रैव ग्रहणवता प्रातिपदिकेन तदन्त विधिर्नास्ति इति नियमः आयाति। अथ च यत्र केवलं प्रातिपदिकस्यैव ग्रहणं भवति तत्र व्यविदेशोद्भावः प्रातिपदिकेन इति परिभाषायाः अपि प्रवृत्तिर्भवति। किन्तु अत्र किमस्ति? प्रातिपदिकस्य अप्रातिपदिकस्य उभयोर्ग्रहणं वर्तते। उभयोर्ग्रहणं वर्तते इत्यस्य किं तात्पर्यम् इत्यपि विषये अत्र चिन्तनीयमस्ति। यतोहि प्रातिपदिक ज्ञात प्रातिपदिकात् प्रातिपदिकात् इत्यस्य अधिकारः वर्तते। अधिकारस्य सत्त्वात् अत्र तु प्रातिपदिकस्य ग्रहणं केवलं प्रातिपदिकस्यैव ग्रहणं वर्तते। कथम् अप्रातिपदिकेन अप्रातिपदिकस्यापि ग्रहणं भवति इति विषये अपि चिन्तनं करणीयं भवति। अतएव नैतत् प्रातिपदिक ग्रहणम् इति विषये अत्र उच्यते। अत्र उगित उक इत यस्य तदुक इति शब्दस्वरूप मात्रम् अन्य पदार्थः आश्रियते। अन्य पदार्थः यः आश्रियते कीदृशः आश्रियते? उक इत यस्य तदुक। अतः शब्दस्वरूप मात्रम् अत्र अन्य पदार्थः भवति, न तु प्रातिपदिकम् अन्य पदार्थत्वेन अङ्गीक्रियते। अतः प्रातिपदिकार्थः प्रातिपदिकार्थयोः ग्रहणम् अनेन सिद्ध्यते। अतएव अत्र तादृशं व्याख्यानम् अत्र कृतं वर्तते। शब्दस्वरूपमादाय अतएव लिखितं शब्दस्वरूप मात्रम् अत्र। एवमेव अत्रापि व्यविदेशोद्भावने इति विषये कैयटः कथयति। प्रयोग भेदेन भवान् भवति इति यत् शब्दस्वरूप तस्य अयं भवत् शब्दः अन्तः इति कल्पनया इत्यर्थः। एतेन विधिना विस्तदन्तः इत्यत्र स्वरूपम् इति निवृत्तं दर्शितं भवति। तेन गोक्षीरम् इत्यादौ गोस्त्रीय इति ह्रस्वः न भवति इत्यादि रूपेण तत्र चिन्तितं वर्तते। फलतः अत्र अनेन आयातं यत् उगितः प्रातिपदिक इत्यपक्षः ज्यायान् उगिदान्तात् प्रातिपदिका इत्यपक्षः ज्यायान् उभयत्र पक्षे न कश्चन दोषः। तर्हि पुनः स्मारयति एकः दोषः तु उभयत्र वर्तते। निर्गोमति निर्यवमति इत्यत्र तु न कश्चन विचारः दत्तः वर्तते समाधानरूपः। तौजति किं कारणं? प्रत्ययग्रहणीयवास विहितस्तदादेर् ग्रहणम् अत्र तदादित्वे निर्गोमति इत्यस्य
निर्गोमत शब्द से निर्यवमत शब्द से ग्रहणम न स्यात् तदा उच्यते नैतत् प्रत्यय ग्रहणम। अत्रापि केवलं प्रत्यय ग्रहण से अपि प्रत्यया प्रत्यययोः ग्रहणम वर्तते। कथम उच्यते वर्णोऽपि उगित प्रत्ययोऽपि उगित प्रातिपदिकमपि उगित। अत्र उगित्वेन न केवलं प्रत्ययः गृह्यते, वर्णोऽपि उगित गृह्यते, प्रत्ययोऽपि उगित गृह्यते, प्रातिपदिकमपि उगित गृह्यते। यथा एषां त्रयाणाम् उगित्वेन ग्रहणं भवति, फलतः अत्र केवलं प्रत्ययस्यैव उगितत्वं जायते, न तु अप्रत्ययस्य इति न वक्तुं शक्यते इति कृत्वा प्रत्यययोरेव अत्र ग्रहणं, न केवलं प्रत्ययग्रहणं वर्तते। अतः अत्र प्रत्ययग्रहणे समासवितस्तदादेर्ग्रहणम् इति नियमः अत्र न प्रवर्तते, तेन न कश्चन दोषः। एवं तत्र अग्रे धातोरुगितः प्रतिषेध धातोरुगितः प्रतिषेधो वक्तव्य उखासद् ब्राह्मणी प्रणध्वद् ब्राह्मणी इति तु तत्र काशिका ग्रंथे व्याख्यातम्, तथैव अत्रापि समाधानं बोध्यम्। अंचतैश्चोपसंख्यानम्, अंचतैश्चोपसंख्यान अंच धातुः अत्र धातु उगितत्वेन गृह्यतेन प्राची प्रतीच इत्यत्र उगित सिद्ध्यति। उगितिश्च अतिग्रहणात् सिद्धम अधातुः। उगित इति अंचति ग्रहणात्, उगित इत्यत्र अंच धातोः ग्रहणात् अधातोः सिद्धम्। अंचति ग्रहणं नियमार्थं भविष्यति। अंचितेरेव उगितः धातोः ग्रहणं भवति, कस्यचित् अन्यस्य धातोः उगितः ग्रहणं न भवति। अतः धातोः उगितत्वेन केवलम् अंचु धातुरेव गृह्यते, अन्यस्य ग्रहणं न क्रियते। एवं रूपेण एतस्यापि व्याख्यानम् इति सूत्रस्यापि व्याख्यानम् अत्र सञ्जातमस्ति। अग्रे तावत् सूत्रमस्ति वनोरच। वनोरच इति सूत्रस्य विषये काशिका ग्रन्थे कीदृशः विचारः तत्र तव पूर्वम् उच्यते। वन्नन्तात् प्रातिपदिका स्त्रियां ङी प्रत्ययः भवति। अत्र वन प्रत्यान्त, वन इत्यत्र क्वनिप् वनिप्, अत्र क्वनिप् प्रत्यान्तः वनिप् प्रत्यान्तः एते शब्दाः वर्तन्ते। तो अत्र एवं क्वनिप् वनिप् प्रत्यान्तः यः कश्चन शब्दः वर्तते, स एव वन्नन्तः भवति। एवं वन्नन्तात् प्रातिपदिकात् स्त्रियां ङी प्रत्ययः भवति। तत्र यः नकारः भवति तत्र रेफादेशस्य रोच रेफश्चान्तादेशः, यथा धीवरी इति शब्दः। धीवरी अत्र शब्दः वर्तते। अत्र धी धातोः यदा वनिप् प्रत्ययः वर्तते तदा धीवन् इति भवति। एवमेव तत्र पा धातोः यदा वनिप् प्रत्ययः तदा क्वनिप् प्रत्ययः तदा पीवरि इति भवति। अत्र ईत्वं जायते। तो अत्र वनिप् तत्र क्वनिप् वनिप् वनिपाम् अत्र प्रत्ययत्रयम्, क्वनिप् प्रत्ययः एवं तत्र वनिप् प्रत्ययः ग्वनिप् प्रत्ययः, प्रत्ययत्रयम् अत्र गृह्यते। तेन वनषण संभक्तौ वनियाचने इति धातोः विजन्तयोः अत्र ग्रहणं स्यात्। विजन्तयोः कुतः ग्रहणं भवति तदा उच्यते प्रत्यया प्रत्ययोः प्रत्यस्यै ग्रहणम् इति परिभाषया। अत्र वन धातोः सन धातोः वनु धातोः वन्त्वेन ग्रहणं न भवति, अपितु वनिप् क्वनिप् वनिप् ग्वनिप् प्रत्ययानामेव ग्रहणमत्र जायते। अतएव शूनः निष्क्रान्तः युवानम् अतिक्रान्तः निःशूनि अतियूनि अत्र न भवति। कथं तत्र अनर्थकत्वात्। एवं शर्वरी इति कथं सिद्ध्यति। शर्वरी श्रीहिंसायां धातुः अन्यो दृश्यते सूत्रेण वनिप् प्रत्यये अत्र गुणिकृते अत्र शर्व वन इति भवति। स्त्रीत्वयोक्षां घीपि कृते सति शर्वरी इति। एवं पा धातोः तत्र क्वनिप् प्रत्ययः ईत्वे सति पीवन इति भवति। स्त्रीत्वयोक्षायां मनोरचितेन घी रेफै च कृते सति पीवरी। एवं धीवरी इत्यत्रापि बोध्यम्। परलोकदृश्वरी परलोकं पश्यति या इति विग्रहे अत्र परलोक पूर्वका दृश्य धातुः अत्र क्वनिप् प्रत्ययः भवति।
क्वनि प्रत्यत्र केवल वन इति अवशिष्यते परिदृश्य वन स्त्रीत्वेक्षाम अत्र वनो रचति सूत्रेणैव अत्र ङीपि कृते रेफस्य च विधाने अत्र परलोकदृश्वरी इति रूपं जायते। अन्येभ्यो इति ङीप् सिद्धे तत्संयोग रेफ विधानार्थम यद्यपि अन्येभ्यो ङीप् सूत्रेण ङीप् प्रत्ययः भवितुमर्हति किन्तु अत्र ङीप् संयोगेन रेफा तत्र रेफान्तः देशः न भवितुमर्हति तद् वनो रचित पृथक् सूत्रमत्र कृतं वर्तते। वनो न हषः प्राप्तो ङीप् रौ उभौ अपि प्रतिषिध्येते सह युद्ध्वा ब्राह्मणी। अर्थात अत्र वनो न हषः प्राप्तौ ङीप् रौ उभौ अत्र प्रतिषेध्येते वनः तत्र एवं रूपेण एतस्य तात्पर्यं भवति विहित विशेषण ग्रहणं हषन्तात् धातु अर्थात यह धातु हषन्तः धातु वर्तते। हषन्तात् धातोः यह वन प्रत्ययः तदन्तात् प्रत्ययात् ङीप् प्रत्ययः रेफादेशश्च रेफान्तादेशश्च न भवति इति तात्पर्यं वर्तते। तेन अत्र शर्वरी इत्यत्र प्रतिषेधः न भवति। ओण्लि अपनयने वनिक् बिड्वनो इनासिक स्यात् इत्यात्ते आवादेशे अवावा इत्यत्र सम्प्रति हषः इति प्रयोगः वर्तते। सयुद्ध्वा तत्रापि यथा स पूर्वक युद्ध धातु अत्र युद्ध धातुः यः वर्तते स हषन्तः वर्तते। अत्र सयुद्ध्वा ब्राह्मणी इत्येव तत्र टापि सति टिलोपे सयुद्ध्वा इति भवति किन्तु अत्र सयुध्वरी इति न भवति। एवं रूपेण काशिका ग्रन्थे एतत् सूत्रस्य व्याख्यानं वर्तते। वनो रच इति सूत्रस्य विषये यत् भाष्यग्रन्थः वर्तते तस्मिन् विषये वयम् आगामिनि दिने एतस्य विषये व्याख्यानं कुर्मः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।